റേഡിയോ ആകാശവാണി സംപ്രതി വാർത്താഹ ശ്രൂയന്താം പ്രവാചിക നിധി തിവാരി ആദൌ മുഖ്യ വാർത്താഹ देशे बालेभ्यः प्रथमायाः आभासीय विज्ञान प्रयोगशालायाः शुभारम्भम् अभवत् ऑल इंडिया रेडियो दूरदर्शनम् च मलेशियायाः कुआलालम्पुरे एबीयू यूनेस्को एकविंशत्युत्तर द्विसहस्रतमस्य शान्ति जनसंचार पुरस्कार कार्यक्रमे अनेके पुरस्काराः विजितवन्तौ अपि च राष्ट्रव्यापी सूच्यौषधकरणाभियानान्तर्गतं साम्प्रतं यावत् आराष्ट्रे 45 लक्षाधिक 17 कोट्योत्तर 1 अर्बुद संख्याकानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड मसूरणं अवश्यं स्वीकुर्वन्तु, असावधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, यतोहि औषधमपि समवधानतापि। इदानीं वार्ताः विस्तरेण। देशे बालेभ्यः प्रथमायाः आभासीय विज्ञान प्रयोगशालायाः शुभारम्भम् अभवत्। विज्ञान एवं प्रौद्योगिकी मन्त्री डॉ जितेन्द्र सिंहः ह्यः CSIR इत्यस्य जिज्ञासा कार्यक्रमस्य अन्तर्गतं बालेभ्य भारतस्य प्रथमायाः आभासीय विज्ञान प्रयोगशालायाः शुभारम्भम् अकरोत्। इयं प्रयोगशाला विद्यार्थिनः सम्पूर्णदेशस्य वैज्ञानिकैः साकं सम्बन्धं संस्थापयिष्यति। अवसरेऽस्मिन् डॉ सिंहः अकथयत् यत् अस्याः प्रयोगशालायाः उद्देश्यः गुणवत्तापूर्वकं शोधप्रदर्शनं नवाचार शिक्षणस्य च सौविध्यम् अस्ति। केन्द्रीय पर्यटन एवं संस्कृति मन्त्री जी किशन रेड्डी प्रोक्तवान् यत् डॉ बी आर अम्बेडकर वर्यस्य पुण्यतिथौ दिसम्बर मासस्य 6 दिनांके अनुसूचित जाति वर्गेभ्य छात्रेभ्य छात्रवृत्ति प्रदास्यते। अपि च पञ्चदिवसात्मकस्य पञ्चतीर्थ इत्यस्य कार्यक्रमस्य अपि आयोजनं भविष्यति। पञ्चतीर्थ इत्यस्मिन् कार्यक्रमे अम्बेडकर वर्यस्य जन्मस्थानं दीक्षाभूमिः इत्यादयः सम्मिलिताः सन्ति। ऑल इंडिया रेडियो दूरदर्शनं च मलेशियायाः कुआलालम्पुरे आयोजिते एबीयू यूनेस्को एकविंशत्युत्तर द्विसहस्रतमस्य शान्ति जनसंचार पुरस्कार कार्यक्रमे अनेके पुरस्काराः विजितवन्तौ। अयं कार्यक्रमः नवम्बर मासस्य 17 दिनांके सम्पन्नः जातः। प्रधानमन्त्री नरेन्द्र मोदी अस्य मासस्य 28 दिनांके रविवासरे आकाशवाणीतः मन की बात इत्यस्मिन् कार्यक्रमे देश विदेशस्थैः जनैः साकं स्वविचारान् संविभाजयिष्यति। राष्ट्रव्यापी सूच्यौषधीकरणाभियानान्तर्गतं साम्प्रतं यावत् आराष्ट्रे 45 लक्षाधिक 17 कोट्योत्तर 1 अब्ज संख्याकानि सूच्यौषधानि जनेभ्य प्रदत्तानि। 63 कोरोना सूच्यौषधानि ह्यः जनेभ्य प्रदत्तानि। अपि च स्वास्थ्यमन्त्रालयेन प्रोक्तं यत् स्वस्थतामितिश्च 98.31% अस्ति। स्वास्थ्यमन्त्रालयेन एतदपि उक्तं यत् विगतास् 24 होरास् प्रायशः 33 लक्षमितानि सूच्यौषधानि जनाः लब्धवन्तः। मन्त्रालयेन उक्तं यत् विगतास् 24 होरास् प्रायशः 33 लक्षमितानि सूच्यौषधानि जनाः लब्धवन्तः। वार्ताः